ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः अध सप्तविंशतितमोऽध्यायः। श्रीभगवानुवाच प्रकृतिस्थोऽपि पुरुषो नाज्यते प्राकृतैर्गुणैः अविकारादकृत् कर्तृत्वात् निर्गुणत्वात् जलार्कवत् स एष यर्हि प्रकृतेर्गुणेष्वभिविषञ्जते अहं क्रियाविमूढात्मा कर्तास्मीत्यभिमन्यते तेन संसारपदवीम् अवशोभ्येत्य निर्वृतः प्रासङ्गिकैकर्मदोषै सदः सन्मिश्रयोनिषु अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्नेनर्थगाद्गमो यथा अद एव शनैश्चित्तं प्रसक्तमसदां पथि भक्तियोगेन तीव्रेण विरक्त्या च नयेद्वशम् यमादिभिर्योगपदैभ्य संश्रद्धयान्वितः मयि भावेन सत्येन मत्कथाश्रवणेन च सर्वभूतसमत्वेन निर्वैरेण प्रसङ्गतः ब्रह्मचर्येण मौनेन स्वधर्मेण बलीयसा यदृच्छयोपलब्धेन सन्तुष्टो मिदभुङ्मुनिः विविक्तः शरणः शान्तो मैत्रः करुण आत्मवान् सानुबन्धे च देहेऽस्मिन् न कुर्वन्न सदाग्रहम् ज्ञानेन दृष्टतत्त्वेन प्रकृते पुरुषस्य च निवृत्तबुद्ध्यवस्थानो भूरिभूतान्यदर्शनः उपलभ्यात्मानमात्मानं चक्षुषेवार्कमात्मदकृत् मुक्तलिङ्गं सदा भासम् असदि प्रतिपद्यते सदो बन्धुमसच्चक्षुर् सर्वानुस्यूतमद्वयं यथा जलस्थ आभास स्थलस्थेनावदृश्यते स्वाभासेन तदा सूर्यो जलस्थेन दिवि स्थितः एवं त्रिवृदहङ्कारो भूतेन्द्रियमनोमयैः स्वाभासैर्लक्ष्मिदोक्तेन सदाभासेन सत्यदृक् भूतः सूक्ष्मेन्द्रियमनो बुद्ध्यादिष्विह निद्रया लीनेष्वसदि यस्तत्र विनिद्रो न निरहं क्रियः मन्यमानस्तदात्मानम् अनष्टो नष्टवन्मृषा नष्टेऽहं करेण दृष्टा नष्टवित्त इवातुरः एवं प्रत्यवमस्मृश्यासाम् आवात्मानं प्रतिपद्यते साहङ्गारस्य द्रव्यस्य योऽवस्थानमनुग्रहः देवहूतिरुवाच पुरुषं प्रकृतिर्ब्रह्मन् न विमुञ्जति कर्हिचित् अन्योन्यापाश्रयत्वाच्च नित्यत्वादयनो प्रभो यथा गन्धस्य भूमेश्च न भावो व्यतिरेकतः अपां रसस्य च याथा तदा बुद्धे परस्य च अकर्तुकर्मबन्धोऽयं पुरुषस्य यदाश्रयः गुणेषु तत्सु प्रकृतेः कैवल्यं तेष्वदःखदम् क्वचित्तत्त्वावमर्शेन निवृतं भयमुद्भणम् अनिमित्तनिमित्तत्वात् पुनः प्रतिवष्टितद श्रीभगवानुवाच अनिमित्तनिमित्तेन स्वधर्मेणामलात्मना तीव्रया मयि भक्त्या च श्रुतसम्भृतया चिरम् ज्ञानेन दृष्टतत्त्वेन वैराग्येण बलीयसा तपोयुक्तेन योगेन तीव्रेणात्मनसामाधिना प्रकृतिपुरुषस्येह दह्यमाना त्वहर्निशं तिरोभवित्रिशनकैर ज्ञेयर्या निवारिणिः भूतभक्ता भागा परित्यक्ता दृष्टदोषा च नित्यशः नेश्वरस्याशुभं दत्ते स्वे महिन्मी स्थितस्य च यदा ह्यप्रतिबुद्धस्य प्रस्वापो बह्वनर्थभृद् स एव प्रतिबुद्धस्य न वै मोहाय कल्पते एवं विदितत्तत्त्वस्य प्रकृतिर्मयि मानसं युञ्जतो नापकुरुते आत्मा रामस्य कर्हिचित् यदैवमध्यात्मरतः कालेन बहुजन्मनां सर्वत्र जातवैराग्य आब्रह्मभुवनात् मुनिः
मद्भक्तप्रतिबुद्धार्तो मत्प्रसादेन भूयसा निःश्रेयसं स्वसंस्थानं कैवल्याख्यामदाश्रयं प्राप्नोति ह्याञ्जसा धीरः स्वदृशा छिन्न संशयः यद्गत्वा न निवर्तेद योगी लिङ्गाद्विनिर्गमे यदा न योगोपचितासु चेतो मया मायासु सिद्धस्य विजज्जगदेङ्गः अनन्यकेतुष्वदमे गति स्यात् दात्यन्दिगीयत्र न मृत्युहासक इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने सप्तविंशतितमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।